आजनीपति धीनाम वित्रयवते गुरुब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरुस्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। ओम जातवेदसे सुनवामसोममराति यतो निदहति वेदः स नः परुषतति दुर्गाणि विश्वानामेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्म फलेषु जुष्टाम् दुर्गाम् देवीम् शरणमहम् प्रपद्ये सुतरसि सरसे नमः। अग्ने त्वम् वारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वाश्च पृथ्वे बहुलान उर्वी भवा लोकायतनया विषम्योः विश्वानि नो दुर्गः जातवेदः सिन्धम् नावादुरितादिवतिलैषी अग्ने अत्रिवन्मनसा कृणानो अस्माकम् बोध्य पिता तनूना पृतनाजतकम् सहमानमुग्रमग्निकम् हुवेम परमात्सदस्तात् स नः परुषतति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषि गमेभ्य अध्वरेषु सनाच्च होता नव्यश्च सत्स्वी स्वाङ्क्षाग्ने सर्वम् विप्रयस्वास्मभ्यम् च नौ भगवाय यजस्व गोभ्यज्यष्टमयजो निषक्तम् तवेन्द्रविष्णो रणु सञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवी लोक इहमादयन्त कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। अनेन यजमानस्य नूतनग्रह प्रवेशाङ्गभूत नूतन गृहे सम्पूर्ण वास्तुदोष नरघोष दोष परिहारार्थम् कूष्माण्ड बलिम् ददामि। चिन्नगा मुत्तानि मूडु सार्लु इला तिप्पंडि। ओम ध्रुवाद्यो ध्रुवामृथिवी ध्रुवम् विश्वमिदम् जगत् ध्रुवाः पर्वतायिने ध्रुवो राजा विचामयम् इहैवैधिमाव्यधिष्ठाः इहैवैधिमाव्यधिष्ठाः पर्वत इवा विचाचलिः इन्द्र इवेह ध्रुवस्तिष्ठ इह राष्ट्रमुधारया कूष्मान्दबलिम् ददामि। कूष्मान्दबलिम् ददामि अयम् मुहूर्तः शुभमुहूर्त अस्तु ॐ मृदङ्गा एतत् सुमहोत्सकाले सूर्याद्रियान्नवानाम् ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धि अस्तु तथास्तु अस्तु। ॐ मृदङ्ग सुमङ्गलीर्यम् वदो दिवाकम् समितमश्चल सौभाग्यमस्मै रत्नायाधास्मै नारिकेल बलिम् ददामि अयम् मुहूर्तः शुभमुहूर्त अस्तु। ॐ सुमङ्गलीर्यम् मधोरिमाकम् समेतवस्यताम् सौभाग्यचैवेण्डि सौभाग्यस्तम् विपरीतनःस्तम् विपरीतनः तविशिषिन्दि। ओम् शुभो कुङ्कुमा अत्यन्तवत्रकारि नामाः नवधान्यादि तीसुकोण्डि
రాహవేకేతవే నమః గరపం మీద వేసేసేయండి. రాహవేకేతవే నమః నవధాన్యాన్ని నిక్షిప్య ఓం తదంగ లక్ష్మీం క్షీరముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం దాసీభూత సమస్త దేవ వనితాం లోకైకదేవాం పురాం శ్రీమన్మంద కటాక్షలబ్ధ విభవద్ బ్రహ్మేంద్ర గంగాధరం त्वां त्रैलोक्यकुटुम्बिनीं सरथिजां वन्दे मुकुन्द प्रियां शुद्धलक्ष्मीर्मोक्ष लक्ष्मीर्प्रसन्ना मम सर्वदा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। अनेन नूतन ग्रह प्रवेश मुहूर्त शुभ मुहूर्त मुहूर्त काले सूर्यादीनां धमानां ग्रहाणां राइट बेटी आनुकूल्यता फल सिद्धिरस्तु तथास्तु। ॐ गच्छं ज्योतिर्श्रीमहे गातुं यज्ञाय यज्ञवतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् इलन् ॐ गच्छं ज्योतिर्श्रीमहे स्वस्तिरस्तु नः देवेदं सर्वमुन्नेव यद्भूतं यच्छ भव्यम् एव असुरां मृगत्वशेषानः यदन्येनाधिरोहतीम् एतावानस्य महिमा अदोऽध्यायागश्च पूरुषः आदोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवे त्रिपादोद्धरुदैपुरुषः आदो सासानशनीलभिराडजायत विराजो अधिपुरुषः स जातो अत्यरिष्यते परिधयः त्रिसप्त समिल कृताः देवा यद्यज्ञम् तन्वानाः अपत्न्यम् पुरुषम् वसुयम् तम् यज्ञम् बर्हिष प्रोक्षन् पुरुषम् जातमग्रतः संमृतम् वृषदाज्ञे आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः अजस्वामानि यज्ञिरे छन्दागुंसि यज्ञिरे तस्मादजायत तस्मादश्वाजायन्त एके च भयावतः कल्पयन् मुखं किमस्य कौ बाहु प्राभूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरूतनस्य यद्वैश्यः अत्यागम् श्रोत्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् आदित्यवह्नम् तमसः परस्तादे अमेयम् विद्वानमृत इह भवति
नान्य पंथा विद्यते जनाय प्रजापतिश्चर गर्भे अन्तः अजायमानो बहुधा विजायते रस्य धीराः परिजानन्ति योनिम् मरीचीनां पदरिच्छं देवेदसः यो देवेभ्यागपति यो देवानाम्बुरोहितः ऊर्भो यो देवेभ्यो जातः नमो रुचाय ब्राह्मजे रुचं ब्राह्मं जनयन्तः देवाग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रीष्यते लक्ष्मीश्चवत्र्योट नवधान्या रीष्यते लक्ष्मीश्चवत्र्यो होरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषाणाम् अमं मनीषाणाम् सर्वं मनीषाणाम् अक्षं जोरावृणीमहे अक्षं जोरावृणीमहे गातं यज्ञाय गातं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओम या प्रणेरिया भला पुष्पा याश्च पुष्पणे अनिमकायल पेटेसि याफ्रनेरिया भला पुष्पा याश्च पुष्पणे बृहस्पति दूत ओम चंद्रमा स्वाहा पशु अलम मनोरथ बलम पुत्र पौत्र प्रवर्धनम यस्मादु तस्मादु शिवम् ईश्वरदशान्तिं प्रयच्छामि प्रयच्छामि अदश्यान्तिं प्रयच्छामि सौभाग्यमस्वीयाधास्तं विपरीतः अवधान्यानिं निक्षिप्य ओं गंगा नारिकेल बलां निक्षिप्य भास्कराय विद्महे महाद्युतिकराय धीमहि अन्नो आदित्यः प्रचोदयात् अन्नो आदित्यः प्रचोदयात् अयं मुहूर्त शुभ मुहूर्त अस्तु ఓం గురంజా సుమంగళీర్యం మధోరిమాకం సమేతమశ్చదామట మీరు కూడా లోపలికి వచ్చేసేయండి సౌభాగ్య మస్కై దత్వాయాధాస్తం విపరీతనః इंद्र गोपा हरिश्चंद्र स्मर मुनि मुनि का मुनि गोपा मुनि
फोटो फोटो ఇప్పుడందరూ పాట పాడాలి మీరు పిల్లలు సమన్వి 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 పాట పాడు శ్లోకం చెప్పు చెప్పు శ్లోకం ఏదో ఒక శ్లోకం పాట పాడు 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 ఇక్కడ తీస్తున్నారు కెమెరా పాడు టూ త్రీ నిర్మాణ సుఖదాయిని నిత్య సుహాసి రూపా శ్రీకంఠాన్న సరివిని